Welcome to EPG Pathshala. EPG पाठशालायाः कृते हार्दिकं स्वागतं व्याहरामि। अहं डाक्टर् STK Srirangacharyulu, आन्ध्रदेशे राजमहेन्द्रनगरे संस्कृतकलाशालायाम् अध्यक्षपदवीं निरूह्य इदानीं निवृत्तोऽस्मि। अद्य तावत् सर्वतन्त्रस्वतन्त्रस्य भट्टोजिदीक्षितकर्तृकस्य कारिकाग्रन्थस्य व्याख्यानभूते भूषणसारग्रन्थे कतिपयान् अंशान् प्रस्तौमि। तत्र मुख्याः अंशाः कृतेरेव आख्यातार्थः इति नैयायिकमतस्य विवरणं, तिङन्ते कर्तृकर्मबोधयोः व्यवस्था, तत्र प्रमाणानि, प्राभाकरादीनां मीमांसकानाम् आख्यातार्थविषये अभिप्रायविशेषः, एवं नैयायिकमते रथो गच्छति इत्याद्यचेतनेषु बोधप्रकारः, चेतनाचेतनविषयेषु आख्यातार्थविषये वैयाकरणानां सिद्धान्तः इत्येतान् विषयान् अत्र इदानीं प्रस्तौमि। प्रथमतः कृतेरेव आख्यातार्थः इति नैयायिकमतस्य स्वरूपं। फलानुकूलव्यापारः धात्वर्थः, तदनुकूलाकृतिः आख्यातार्थः। अत्र आख्यातशब्दस्य तिङ्प्रत्ययः इत्यर्थः। तस्याश्च आश्रितासम्बन्धेन अविशेषणीभूतप्रथमान्तार्थे अन्वयः। स च चैत्रस्तुणुरम्पचिति इत्यादौ कर्तरिलकारे चैत्रादिः, पचिते तण्डुलश्चैत्रेण इत्यादौ कर्मणिलकारे तण्डुलादिश्च। तथा च कर्तृलकारस्थले विक्लित्यनुकूलव्यापारानुकूलकृतिमान् चैत्रः इति शाब्दबोधः। कर्मणिलकारे कृतिः तृतीयार्थः, तत्र प्रकृत्यर्थस्य संवेदत्वसम्बन्धेन अन्वयः, तस्याश्च जन्यतासम्बन्धेन धात्वर्थव्यापारे अन्वयः, तस्य च जन्यतासम्बन्धेनैव फले अन्वयः, तस्य च निरूपितत्वसम्बन्धेन आख्यातार्थे आश्रिये अन्वयः, तस्य च प्रथमान्तार्थे अन्वयः। एवं रीत्या प्रथमान्तार्थस्यैव विशेष्यत्वं प्राधान्यं च नैयायिकमते। तथा च चैत्रसमवेत कृतिजन्य व्यापारजन्य फलनिरूपित आश्रितावान् तण्डुलयति प्रथमान्तमुख्यविशेष्यकबोधः। परन्तु प्रकृतिप्रत्ययार्थयोः प्रत्ययार्थस्य प्राधान्यम् इति मते इव आख्यातार्थकृतेः विशेषणतया प्रथमान्तार्थे अन्वयः इति प्रथमान्तार्थमुख्यविशेष्यवादिनां मतेपि पश्चिमृगो धावति अपचितबोधनं देवदत्तः पश्य इत्यादौ एकवाक्यता प्रतिपादकमहाभाष्यविरोधः दुर्वार एव। प्रत्ययार्थस्य प्राधान्ये यथा पश्चिमृगो धावति इत्यादौ एकवाक्यता न सिद्ध्यति, तथा कृतिरेव आख्यातार्थः सर्वथा प्रथमान्तार्थस्यैव प्राधान्यम् इति नैयायिकमतेपि एकवाक्यता न सिद्ध्यति तिङन्तद्वैगणितवाक्ये। किञ्च ऋष्यनुभवविरोधोऽपि प्रसज्यते। यतो हि मीमांसका अपि भावनामुख्यविशेष्यकै एव बोधयति, तम् उपवर्णयन्ति। तथा च जैमिनेः सूत्रं तद्भूतानां क्रियार्थेन समाम्नायः अर्धस्य तन्निमित्तत्वात् इति। धातुसम्बन्धे प्रत्ययः इति भगवतः पाणिनेः सूत्रमपि भावनामुख्यविशेष्यकबोधमेव उपोद्बलयति। न केवलं जैमिनेः सूत्रं, किन्तु पाणिनिसूत्रमपि भावनामुख्यविशेष्यकबोधस्यैव प्राधान्यं बोधयति। किञ्च क्रियाकालः योगाभिधायी आख्यातं धात्वर्थमात्रञ्च कालाभिधानविशिष्टम् इति न्यायभाष्यकारवचनमपि दृश्यते। तस्माच्च प्रथमान्तार्थमुख्यविशेषिकबोधस्वीकारे एवं रीत्या ऋषिवचनविरोधः दुर्वार एव। अतः आख्यातार्थकर्तृकर्मप्रकारकबोधे धातुजन्य उपस्थितिः भावनात्वावच्छिन्नविषयतया हेतुः इति कार्यकारणभावस्वीकारात् भावनामुख्यविशेषिकबोधस्वीकारे एव स्वीकार एव जायान्। एवञ्च पचतीत्यत्र एकाश्रीका पाकानुकूला भावना, पच्यते इत्यत्र कर्मदिगन्तेपि एकाश्रीका या विकृतिः तदनुकूला भावना इति भावनामुख्यविशेषिकबोधः। भावाख्याते तु भावनैव प्रधानं, प्रत्ययस्तु केवलप्रकृत्यर्थानुवादक एव। अत्र संख्यासम्बन्धाभावात् तु न द्विवचनबहुवचने किन्तु औत्सर्गिक एकवचनमेव। यथा चैत्रेण चैत्राभ्यां वा सुप्यते चैत्रकर्तकस्वापः, दत्तविशिष्टः चैत्रकर्तकस्वापः, बहुत्वविशिष्टः चैत्रकर्तकस्वापः इत्येवं रीत्या शाब्दबोधः। कर्तृकर्मणोः आख्यातार्थत्व मते कर्तृबोधस्य कर्मबोधस्य च का वा व्यवस्था इति चेत् पचति इत्यादौ तिगन्ते फलव्यापारौ धात्वर्थौ, कर्ता कर्म च त्रिगर्थः। तेन पचति इत्यादौ कर्तृबोधस्य कर्मबोधस्य च अवकाशः वर्तते। एवं पच्यति इति कर्मतिगन्तेपि कर्तृबोधस्य कर्मबोधस्य च अवकाशः, परन्तु कर्तृदिगन्ते कर्तृबोधः कर्मदिगन्ते कर्मबोधः न्याय्यः। किञ्च उभयत्र उभयबोधवत् कर्तृदिगन्ते कर्मबोधः कर्मदिगन्ते कर्तृबोधः इति व्यत्यस्ततया बोधः कुतो न भवति इति शङ्का जायते। तस्य समाधानमेव इयं दीक्षितोक्ता कारिका वैयाकरणमतोन्मज्जने फलव्यापारयोः तत्र फले तङ्यक्षिणादयः व्यापारे शिप्सनमाद्यस्तु द्योतयन्ति आश्रयान्वयम्। तस्याः कारिकायाः अयं भावः। अत्रत्या व्यवस्था सूत्रकारेण पाणिनिना उपदिष्टैव। तिप्तसजि इत्यादि सूत्रेण नवसंख्याकाः तिङ्प्रत्ययाः भगवता सूत्रकारेण उपदिष्टाः। एवं सार्वधातुके यकु इति सूत्रेण धातोः भावकर्मार्थे यक् प्रत्ययः विहितः। एवं चिण्भावकर्मणोरिति सूत्रेण भावकर्मवाचिनि तशब्दे परे चिण् प्रत्ययः विहितः। यदा अभावी अकारी अबोधि इत्यादि एते प्रत्ययाः कर्ममात्रबोधे तात्पर्यग्राहकाः। एवं कर्तरिशपु इति सूत्रेण कर्तर्धकसार्वधातुके परे धातोः शप्रत्ययः इति विकरणप्रत्ययः विहितः। एवं रुदादिभ्यश्नौ तुदादिभ्यश्चः इत्यादिसूत्रैः लकारे कर्तृबोधयति, तत्र शप् श्रमादयः एव द्योतकाः इत्येवं व्यवस्था बोधिता। परन्तु कर्तृकर्मबोधविषये एतादृशी व्यवस्था औत्सर्गिकीति वक्तव्यम्। धातोः शिप्श्रमादियोगे कर्तृबोधः, तङ् यक् चिणादि समभिव्याहारे कर्मबोधः इत्येवं व्यवस्था न सार्वत्रिकी। यतोहि पच्यते तण्डुलः स्वयमेव इत्यादौ यगादिसत्त्वेपि फले आश्रयान्वयः नास्ति, शबाद्यभावेपि आश्रयान्वयः वर्तते एव। किञ्च पच्यते ओदनः स्वयमेव इति कर्मकर्तरि कर्मणः कर्तृत्वविवक्षायां प्रायेण धातूनाम् अकर्मकतया भावे लकाराः एवं कर्तरिलकाराः भवन्ति। अपि च कर्तरिलकारे सति प्रकृततात्पर्यग्राहकस्य कर्मवद्भावेन यगादिसत्त्वेपि न तत्र कर्मबोधः, किन्तु कर्तृबोध एव प्रसिद्धः। यथा शिशुपालवधाख्यमहाकाव्ये महाकविना माघकविना एवं लिखितं चयस्त्विषामित्यवधारितं पुरा ततः शरीरीति विभाविता कृतं विभुर्विभक्तावयवं पुमान् इति क्रमात् अमुन्नारद इत्यबोधि सः इति श्लोकं महाकाव्ये वर्तते। तत्र शिशुपालवधाख्ये काव्ये अस्मिन् श्लोके अबोधि इति प्रयोगे चिण्भावकर्मणोः इति सूत्रेण कर्मणि च्लेह स्थाने चिण् विहितः, परन्तु तत्र कर्मार्थे चिण् प्रत्ययविधानेपि तेन कर्तृबोध एव वक्तव्यः। यतोहि सामान्यविशेषज्ञानपूर्वक एकनारदविषयक ज्ञानानुकूलः कृष्णाभिन्नाश्रयकः अतीतो व्यापारः इति बोधः तत्र। एवं पच्यते ओदनस्वैवेव इत्यत्रापि कर्मवत्कर्मणा तुल्यक्रियः इति सूत्रेण कर्मवद्भावे सार्वधातुके यकु इति सूत्रेण भावकर्मवाचिनि सार्वधातुके परे यग् भवति, तत्रापि व्यापार एव आश्रयान्वयः। अत एव ओदनाभिन्नाश्रयकः पाकानुकूलो व्यापारः इति स्याद्बोधः सिद्ध्यति। तस्मात् कर्तरि लकारे सति कर्मवद्भावेन नाम कर्मवत्कर्मणा तुल्यक्रियः इति सूत्रबोधिते कर्मवद्भावेन सार्वधातुके यकु इत्यादि यगादिसत्त्वेपि तत्र कर्तृबोध एव, यथा क्रमादमुन्नारद इत्युबोधिसः इतिवत्। तस्मात् कर्तृकर्मबोधविषये निरुक्ता व्यवस्था औत्सर्गिकी न सार्वत्रिकी। तिङ्यक्षणादयः इति तु केवल दिक्प्रदर्शनार्थमेव दीक्षितेन ग्रन्थे उक्तं। फलमात्रं धात्वर्थः इति प्राभाकरादीनाम् आशयः। कृतिरेव वाच्यानं व्यापारः इति नैयायिकानाम् आशयः। तत्र विचारः इदानीं प्रस्तौमि। लिङ्ग्लोट्तव्यत्प्रत्ययान्ते एव भावनायाः वाच्यत्वं, सा च भावना प्रत्ययार्थः न न तु धात्वर्थः। लडाद्यन्ते नाम पचति पपाच इत्यादौ प्रकृतिभागे प्रत्ययभागे वा यत्किञ्चिद्रूपायाः वाच्यत्वं नास्ति। कालः संख्या च आख्यातार्थैव, तस्मात् न सर्वाख्यातानां नाम पचति पपाच अपाक्षीत् इत्यादौ न भावनायाः वाच्यत्वं, कार्य अनभिधायित्वात् इति प्राभाकर पार्थसारथि शालिकनाथ सोमनाथादीनां प्रसिद्धमीमांसकानाम् आशयः। कृतिरूपभावनाया एव वाच्यत्वं, न व्यापाररूपभावनायाः वाच्यत्वम् इति नैयायिकानाम् आशयः। परन्तु फलव्यापारयोर्धातुः इति प्रतिज्ञावाक्यमनुसृत्य फलं व्यापारश्च उभयमपि धात्वर्थ एव। तत्रापि व्यापारविषये कृतिः आत्मधर्मः नाम चेतननिष्ठव्यापारः। चेतननिष्ठव्यापारस्यैव कृतिरिति व्यवहारः। शरीरादिनिष्ठाः भूत्कारादयः, तेषां बाह्याः इत्यपि व्यवहारः वर्तते। आन्तरव्यापारः बाह्यव्यापारः इति व्यापारस्य द्वैविध्यं वर्तते। उभयविधोऽपि व्यापारः धात्वर्थ एव, न आख्यातार्थः। तथैव कृतिमात्रं न आख्यातार्थः, कृतेः आख्यातार्थत्वे न अस्माकं विप्रतिपत्तिरस्ति इति वैयाकरणैः उक्तं। कृतिरपि आख्यातार्थः। शरीरनिष्ठव्यापोत्कारादिरूपव्यापारः धात्वर्थ एव। व्यापारशब्देन उभयोरपि ग्रहणम्, आत्मनिष्ठव्यापारस्य ग्रहणं, शरीरादिनिष्ठव्यापारस्यापि ग्रहणम्। एवञ्च पचति इत्यस्य पाकानुकूलो व्यापारः, पाकानुकूला भावना, पाकानुकूला उत्पादना, पाकानुकूला क्रिया इत्येवं रूपेण विवरणं प्रसिद्धमेव लोके। एवं गच्छति इत्यस्य गमनानुकूलो व्यापारः, गमनानुकूला भावना, गमनानुकूला उत्पादना, गमनानुकूला क्रिया इत्येवं रूपेण विवरणं प्रसिद्धमेव। व्यापार इति पदस्य उत्पादना, भावना, क्रिया इत्यादीनि सर्वाणि पर्यायपदान्येव। एवं पचति गच्छति इत्यादि विवरणवाक्ये व्यापारस्य एवं भावनादेश्च स्पष्टं भानात्तु तत्र विवरणं विवरीयमाणयोः समानार्थकत्वनियमम् अनुसृत्य विवरीयमाणवाक्येपि नाम पाकानुकूला भावना, पाकानुकूलो व्यापारः, पाकानुकूला क्रिया इत्येवं विवरणवाक्येपि व्यापारादेः भानम् आवश्यकम्। अन्यथा विवरणस्य शक्तिग्राहकत्वमिति यद् वृद्धोक्तं तद् भज्येत। अतः कृतिरेव वाच्य न व्यापारः नाम आत्मनिष्ठः, आत्मनिष्ठा या कृतिः तस्या एव वाच्यत्वं, न तु शरीरनिष्ठव्यापारस्य इति भेदकल्पनम् अयुक्तमेव। नैयायिकोक्तरीत्या कृतेः वाच्यत्वं युक्तमेव, परन्तु न केवलं कृतेरेव वाच्यत्वं किन्तु सर्वविधव्यापारस्यापि वाच्यत्वम् अङ्गीकार्यम्। अन्यथा भूत्कार अधस्सन्तापनत्वादिना बोधस्य सर्वानुभवसिद्धस्य असिद्धिप्रसङ्गः। न हि लक्षणया तद्बोधः मुख्यार्थवादे तद्योगे रूढितोऽर्थप्रयोजनमिति नियममनुसृत्य अनुपपत्तिप्रतिसन्धानं विना लक्षणाश्रयणं न घटते। यत्र तात्पर्यानुपपत्तिः अथवा अन्वयानुपपत्तिः तत्रैव लक्षणावृत्तिराश्रयणीया इति नियमः। शास्त्रकारैरेव उक्तं मुख्यार्थवादे तद्योगे रूढितोऽर्थप्रयोजनमिति। एतदर्थकत्वेनैव व्यापारो भावनाशैवोत्पादनाशा विचक्रिया इत्युक्तं भट्टोजिदीष्ठितेन। अतः न तत्र लक्षणा आश्रणीया, लक्षणायाः गमकमपि नास्ति। किञ्च अयं कारिकाभागः फलव्यापारयोर्धातुरित्यत्र निर्दिष्टं व्यापारपदं लक्षयति। व्यापारस्तु क्रिया इति लक्षणं। यद्यपि तन्मात्रोक्तौ क्रियादिपद अभिहितक्रियाया अपि धातुवाच्य व्यापाररूपक्रियात्वापत्तिः। अतः क्रियां विशिनष्टि उत्पादना सैवोत्पादना सैव च क्रिया इत्येवं रीत्या सा च क्रिया उत्पाद्यत्वेन अभिधीयमानैव इत्यर्थः। साध्यत्वेन अभिधीयमानेति यावत्। क्रियादिपद अभिहित क्रियायाः सिद्धत्वेन अभिधीयमानत्वात्तु न तत्र अतिव्याप्तिः। अत एव गच्छति भवति पुत्रीयति इत्यादौ गच्छति इत्यादौ परिस्पन्दरूपक्रियायाः भानं, परन्तु अस्ति भवति पुत्रीयति इत्यादौ परिस्पन्दरूपक्रियात्वाभावेऽपि क्रियात्वम् अक्षतमेव। अत एव अस्ति भवति पुत्रीयति इत्यादौ परिस्पन्दरूपक्रियात्वाभावेऽपि क्रियात्वम् अक्षतमेव। तस्मात् कृतिरेव वाच्य न व्यापारः इति नैयायिकमतनिराकरणाय भूवादिसूत्रस्य भाष्यार्थप्रतिपादनाय च यावत् सिद्धमसिद्धं वा साध्यत्वेन अभिधीयते इति हरिग्रन्थ अर्थविवरणाय अर्धद्वय प्रतिपिपादयिषया तन्त्रेण व्यापारो भावना सैवोत्पादना सविचक्रिया इति कारिकार्थः निरमायि सर्वतन्त्रस्वतन्त्रैः श्रीमद्भिः भट्टोजिदीक्षितैः। एवञ्च भावनाभिधः साध्यत्वेन अभिधीयमानः व्यापारविशेषः क्रिया इति क्रियालक्षणं। वैयाकरणमतिरीच्य फलव्यापारयोः धात्वर्थत्वं, तत्र व्यापारशब्देन आत्मनिष्ठव्यापारः शरीरनिष्ठव्यापारश्च अभिधीयते। व्यापारस्य तत्तद्रूपेण वाच्यत्वस्वीकारेण भूत्कारत्वादीनां शक्यतावच्छेदकत्वे नानात्वेन अनगतित्वेन गौरवापत्य कृतिरेव वाच्य कृतित्वं शक्यतावच्छेदकम् इति वदन्ति नैयायिकाः। अपि च वैयाकरणमतिरीच्य व्यापारस्य धात्वर्थतया अङ्गीकारे व्यापारत्वं न शक्यतावच्छेदकं, तेन रूपेण अबोधात्तु तस्य उपाधिरूपत्वेन तत्त्वे गौरवत्वाच्च। एवञ्च इदानीं रथो गच्छति इत्याद्यचेतनेषु कथं बोधः? आत्मनिष्ठः व्यापारः नाम कृतिः प्रत्ययार्थः इति नैयायिकमतमनुसृत्य प्रदो गच्छति इत्याद्यचेतनेषु कथं बोधः इति शङ्का जायते। अस्तु वा व्यापारे लक्षणा स्वीक्रियते, तस्य च प्रथमान्तार्थे आश्रितसम्बन्धेन अन्वयः, तेन गमनानुकूलो व्यापाराश्रयः रथः इति बोधः सिद्ध्यत्येव। यद्यपि यदा चैत्रः रथं नोदयति तेन नोदनेन च रथे गमनं जातं, तथा रथनिष्ठगमनानुकूल नोदनरूपव्यापारवत् चैत्रादौ गच्छति इति प्रयोगापत्तिः। रथो गच्छति इतिवत् चैत्रादौ गच्छति इत्यपि प्रयोगापत्तिः। अतः नैयायिकोक्तरीत्या कृतिरेव आख्यातार्थः इति वक्तुं नैव शक्यते। आश्रयत्वे लक्षणा युक्ता वा, यतोहि निश्चले गमनाश्रयत्वाभावात्तु न गच्छति इति प्रयोगापत्तिः। एवं चैत्रः जानाति इत्यादावपि चेतने चैत्रादौ ज्ञानानुकूलव्यापार अप्रतीत्या व्यापारे लक्षणाश्रयेण अयोगात्तु आश्रयत्वे एव लक्षणा। तेन चैत्रः जानाति इत्यत्र ज्ञानाश्रयश्चैत्रः इति बोधः सिद्ध्यति। एवं घटत्वं विद्यते, घटवस्ति इति प्रयोगः प्रसिद्धः, तथैव घटत्वं विद्यते इत्यादौ कालसम्बन्धित्वं विधेरर्थः। घटे घटत्वं वर्तते, तदर्थकतया घटत्वं विद्यते इति प्रयोगः, तत्र विदुर्धात्वर्थः कालसम्बन्धित्वं विदुर्धात्वर्थः, तस्य च अनुकूलव्यापारः न कश्चित् घटत्वादौ सम्भवति इति आश्रयत्वे लक्षणा आश्रीयते। तस्मात् व्यापारस्य वाच्यत्वे भूत्कालत्वादीनां नानात्वेन भूत्कालः सन्तामर्थ चुल्युपरिधारणत्वादिरूपेण नानात्वेन शकितावच्छेदकगौरवापत्य लाघवात्तु कृतिरेव वाच्या इति नैयायिकानाम् आशयः। अत्र वैयाकरणानां सिद्धान्तः। लोकशास्त्र अनुभवमनुसृत्य व्यापारस्यैव वाच्यत्वं न्याय्यं, न हि तेन शक्यतावच्छेदकगौरवापत्तिः। यतोहि यथा व्यापारे लक्षणाश्रयणे गुरुभूतस्य व्यापारत्वस्य लक्षितावच्छेदकत्वं तथा गुरुभूतस्य व्यापारत्वस्य शक्यतावच्छेदकं न दोषाय भवति, उभयत्र गौरवस्य समत्वात्। यथा गङ्गायां घोषः इत्यादौ लक्षितावच्छेदकत्वस्य गुरुणि गङ्गातीरत्वादौ स्वीक्रियते एव, तदैव शक्यतावच्छेदकस्यापि गुरुधर्मे स्वीकारे न कश्चित् बाधकमस्ति। किञ्च शक्तिलक्षणयोरुभयोरपि पद तदर्थसम्बन्धघटितत्वेन साक्षाद्वैषम्ये वैषम्ये बीजं नास्ति। न हि पचति इत्यस्य पाकं करोति इति क्रिया विवरणदर्शनात् कृतिरेव वाच्या। घटः कृतः अङ्कुरो न कृतः, बीजादिना अङ्कुरः कृतः, रथो गच्छति, रथः गमनं करोति इत्यादि प्रयोगबाहुल्यात् क्रियः यत्र मात्रार्थकत्वं, किन्तु सर्वोऽपि व्यापारः वाच्य एव। अचेतने क्रियाविवरणस्य स्वतन्त्रप्रयोगस्य च लोके दर्शनात्। तस्मात् वैयाकरणमते धातोः व्यापारवाचित्वे पचति पाकं करोति इत्येवं व्यापारसामान्यार्थकक्रियाविवरणेऽपि पचादीनां पोत्कारादौ पोत्कारादित्वेनैव शक्तिः स्वीकार्या, न तु अव्यापारत्वेन। विवरणं तु सामान्यविशेषार्थबोधकत्वात् तु करोति पचत्योः उपपद्यते। अत एव कारके इति सूत्रे भाष्ये महाभाष्ये अधिश्रयण उदकासेचन तण्डुल आवपनैः एवम् उपकर्षणादिक्रियाः कुर्वन्नेभिः देवदत्तः पचतीत्युच्यते इत्यादि पणिभाष्यवचनमेव अत्र प्रमाणं भवितुमर्हति। तस्मात् वैयाकरणमते धातोः व्यापारवाचित्वं पचति पाकं करोति इति व्यापारार्थक नाम सामान्यार्थकक्रियः विवरणदर्शनात् पचादीनां भूत्कारादौ भूत्कारत्वादिनैव शक्तिः स्वीक्रियते, न तु व्यापारत्वेन। विवरणं तु सामान्यविशेषार्थबोधकत्वात् तु करोति पचत्योः उपपद्यते। अत एव पचति इत्युक्ते अधस्सन्तापनत्व भूत्कारत्वादि तत्तद्रूपेण बोधः सर्वानुभवसिद्धः इत्येवम् उपपद्यते। अस्मिन् पाठे कुत्रेव आख्यातार्थः इति नैयायिकमतस्वरूपं, तत्र विप्रतिपत्तयः, एवं तिगन्ते कर्तृबोधस्य कर्मबोधस्य च का व्यवस्था, तादृशकर्तृकर्मबोधविषये निरुक्ता व्यवस्था न सार्वत्रिकी किन्तु औत्सर्गिकी, तथैव फलमात्रं धात्वर्थः इति प्राभाकरमतं, कृतिरेव वाच्या न व्यापारः इति नैयायिकमतं, तत्र उपपत्तयः सिद्धान्तरीत्या ऋषिवचनविरोधात्तु तत्र दोषोद्भावनं, तथैव कृतिरेव वाच्या इति नैयायिकमते अचेतने रथो गच्छति इत्यादि बोधप्रकारः, तत्र वैयाकरणानां सिद्धान्तः नाम सर्वोऽपि व्यापारः धात्वर्थ एव, न केवला कृतिः न केवलः व्यापारः, किन्तु आत्मनिष्ठः शरीरनिष्ठस्य व्यापारः सर्वोऽपि व्यापारः धात्वर्थ एव, सर्वोऽपि व्यापारः वाच्य एव इति वैयाकरणानां सिद्धान्तः इत्येते विषयाः अत्र विचारिताः।